गुरु ब्रह्मा गुरु विष्णु गुरुदेवो महेश्वरः गुरु साक्षात् परम ब्रह्म तस्मै श्री गुरवे नमः। तत्र पराह्यः हेत्पर्यन्तं जातं विज्ञानवादिनां पक्षनिराकरणपर्यन्तं जातं। तत्रैव तदनन्तरं ये ब्रह्मपरिणामं वदन्ति तेषामपि पक्षः खण्डितः। इदानीं पुनः तेनैव उपसंहारः क्रियते। इदानीं पश्यन्तु, अजातं जायते यस्मात् अजातिः प्रकृतिस्ततः प्रकृतेरन्यथा भावः न कथञ्चित् भविष्यति। उक्तैः हेतुभिः अजम् एकं ब्रह्म इति सिद्धम्। एतावत्पर्यन्तम् उक्तैः हेतुभिः ब्रह्म अजम् एकञ्च इति सिद्धम्। यत्पुनः आदौ प्रतिज्ञातं तत्फलोपसंहारार्थः अयं श्लोकः। नाम अजातस्य जन्म न भवति इत्येव खलु पूर्वं प्रतिज्ञातं। यन्न जायते तस्य उत्पत्तिर्न भवति, परिणामः न भवति। पूर्वं यत् प्रतिज्ञातं तस्य तस्य उपसंहारार्थम् इदमारभ्यते। अजातं यच्चित्तं ब्रह्मैव जायते इति वादिभिः परिकल्प्यते। तत् अजातं जायते यस्मात् अजातिः प्रकृतिः तस्य तस्मात् अजातरूपायाः प्रकृतेः अन्यथा भावः जन्म न कथञ्चित् भविष्यति। अत्र पदानां इतस्ततः इतिवत् भाति। जागरूकतया पश्यतु। अजातं जायते इत्युक्तं खलु। अजातं नाम चित्तम् एतावत्पर्यन्तम् अजातं नाम चित्तस्य जन्म नास्ति इति इत्यवसरे स्मः खलु। यथा चित्तदृश्यं न जायते तथा चित्तमपि न जायते इति पूर्वम् उक्तम्। इदानीम् अमुं विषयम् एवं ब्रह्मणः परिणामो न भवति अजत्वात् इत्यमुमपि विषयं मेलयित्वा अत्र वदन्ति। तत्र पश्यतु, अजातं जायते, अजातम् एतावत्पर्यन्तं न जातं यत् चित्तं तत् जायते। कथं जायते? ब्रह्मैव चित्ताकारेण जायते। अवगतम्? यदजं ब्रह्म वर्तते तदेव चित्ताकारेण जायते इति यदुक्तम् इति वदन्ति खलु। तेषां यस्मात् अजातिः प्रकृतिः ततः ततः किम् आगच्छति? प्रकृतिः अजातिः जन्मरहितं जन्मरहिता प्रकृतिः इत्यागच्छति। अतः तस्मादेव कारणात् प्रकृतेः अन्यथा भावः अजायमानायाः प्रकृतेः अन्यथा भावः जन्म
न भवति, न कथञ्चित् केनापि प्रकारेण न भविष्यति इत्यन्वयः। अन्वयः अवगतः इति मन्ये। अत्र यदस्ति तत् पठामि। अजातं यच्चित्तं तद् ब्रह्मैव। इदानीं तादृशं चित्तस्वरूप नाम चित्तं ब्रह्मैव जायते, ब्रह्मैव चित्तम् इत्याकारेण जायते इति वादिभिः परिकल्प्यते। हम्म, तत् अजातं जायते यस्मात् अजातिः प्रकृतिः तस्य, ततः तस्मादेव कारणात् अजातरूपायाः प्रकृतेः अन्यथा भावः जन्म न कथञ्चित् भविष्यति। अवगतं खलु? भवतु। आचार्य अजातं चेत् कथं जायते? नाम तेषाम् अभ्युपगमे पर्यवसानं तथैव भवति। नाम इदानीं घटः वर्तते, घटः एतावत्पर्यन्तम् अनुत्पन्नः। अनुत्पन्नोऽपि घटः जायते इतिवद् वक्तुं शक्यते। अत्र किमुच्यते इत्युक्तौ यत् मूलकारणं वर्तते, मूलकारणस्थले इयं चर्चा भवतु, अथवा मृद् इति वा स्वीकरोतु। इदानीं मृद् वर्तते, मृद् कारकव्यापारात् नाम कुलालव्यापारात् प्रागेव सिद्धत्वात् इदानीं न जायमानं तत्। नाम कुलालव्यापारकाले जायमानं नास्ति, जायमानामृत् नास्ति, किन्तु मृदेव घटाकारेण जायते इति वदन्ति खलु। अस्य कः अर्थः? मृदेव जायते। मूलकारणस्थले यदि आलोचयामः तर्हि किं भवति? प्रधानं जायते, प्रधानं महदाद्याकारेण जायते, ब्रह्म प्रपञ्चाकारेण जायते, नाम अजातमेव जातिरहितमेव जायते इत्युक्तं भवति। अवगतम्? भवतु, अग्रे पश्यामः। एतावत्पर्यन्तं विज्ञानवादिखण्डनं सर्वं जातम्। इदानीम् इतः प्रभृति सर्वमिथ्यात्वं वक्तव्यं। तदानुगुण्येन एवम् उपक्रमः क्रियते। भवतु, एतेषां प्रसिद्धा कारिका एका वर्तते। इदानीं स्मृतौ नास्ति, तत् न बन्धोऽस्ति न मोक्षोऽस्ति परमार्थतः इति क्वचिद् वर्तते। नाम बन्धः मिथ्याभूतः खलु, जीवस्य बन्धः मिथ्याभूतः, मिथ्याभूतः। बन्धस्य मिथ्याभूतत्वात् मोक्षोऽपि मिथ्याभूतः इत्येव वक्तव्यं खलु। एवञ्च जीवस्य बन्धो वा मोक्षो वा किमपि नास्ति इति एतेषां वार्तिकमेकं वर्तते। बहुत्र बहुभिः स्वीकृतं प्रसिद्धं च। तदेव पुनः तादृशमेव पुनः वदन्ति। संसारमोक्षयोः मिथ्यात्वम् अनुक्त्वा वास्तवत्वम् उच्यते चेत् का गतिः, का हानिर्वर्तते इति अत्र वदन्ति। पश्यतु। अयञ्च अपरः आत्मनः संसारमोक्षयोः परमार्थसद्भाववादिनां दोषः उच्यते। आत्मनः संसारमोक्षयोः नाम आत्मसम्बन्धि संसारमोक्षयोः परमार्थसद्भाववादिनां दोषः उच्यते। अवगतं खलु? नाम आत्मनः संसारमोक्षयोः इत्यत्र आत्मसम्बन्धि संसारमोक्षयोः, नाम संसारमोक्षयोः मिथ्यात्वमेव न तु सत्यत्वम् इत्यन्वयः। तत्र पश्यतु। अनादेः अनन्तत्वम् अनादेरनन्तत्वं च संसारस्य न सेत्स्यति, अनन्तता चादिमतः मोक्षस्य न भविष्यति। तत्र स्पष्टमस्ति, पश्यतु। अनादेः संसारः अनादिः खलु, एवञ्च अनादेः संसारस्य अन्तवत्वं नाशः न सेत्स्यति, अनन्तता चादिमतः मोक्षस्य न भविष्यति। मोक्षः आदिमान्, आदिमतः मोक्षस्य अन्तता न भविष्यति। अनन्तता अनन्तता अन्तराहित्यं न भविष्यति जातिमत्वादेव। तस्यैव व्याख्यानं पश्यन्तु।
अनादेः अतीतकोटिरहितस्य संसारस्य अन्तवत्वं समाप्तिः न सेत्स्यति युक्तितः सिद्धिं नोपयास्यति न हि अनादिः सन् अन्तवान् कश्चित् पदार्थः दृष्टः लोके। लोके अनादिः अन्तवांश्च कश्चन पदार्थः दृष्टो वा नैव दृष्टः लोके। अतः संसारस्य अनादित्वे तस्य अनादित्वेन अनादित्वात् संसारस्य अनादित्वं सर्वैः अवश्यम् अङ्गीकर्तव्यं भवति, तत्र गत्यन्तरं नास्ति। एवञ्च संसारस्य अनादित्वात् अन्तवत्वमपि न स्यात्। सत्यत्वे अङ्गीकृते। भवतु बीजाङ्कुरसम्बन्ध नैरन्तर्य विच्छेदो दृष्टः इति चेत् भवतु इदानीं बीजाङ्कुरप्रवाहः वर्तते खलु, सः अनादिः खलु। इदानीं कश्चन इदं स्वीकरोतु, कश्चन वटवृक्षः अस्ति, वटवृक्षः मास्तु अधिककालं इदमस्ति, नारिकेलवृक्षः वर्तते। नारिकेलवृक्षः किं करोति इत्युक्तौ स्वस्य पुत्रवत् किञ्चित् अन्याम् उत्पादयिष्यन्नेव, अन्यं वृक्षम् उत्पादयिष्यन्नेव मृतो भवति अयं वृक्षः खलु। एवञ्च कदाचित् अनादिकालात् अस्य कदलीवृक्षस्य सन्तानम् एवं तथा आगच्छति, बहुकालात् आगच्छन् अस्ति। इदानीं कथञ्चित् केनचित् कारणात् तत्र अयं सन्तानः विच्छिन्नः, नूतनः वृक्षः न जातः केनचित् कारणात्। नाम बहुकालात् अनादिकालात् आगच्छति, किन्तु अत्र सन्तानः विच्छिन्नः केनचित् कारणेन। अत्र अनादेः भङ्गः जातः खलु। बीजाङ्कुरप्रवाहः यः अनादिः, तस्य बीजाङ्कुरप्रवाहस्य अन्तः आगतः इति लोके दृश्यते खलु। बीजाङ्कुरसम्बन्ध नैरन्तर्य विच्छेदः दृष्टः, तथा दृष्टो लोके इति चेत् न एकवस्त्वभावेन अपोदितत्वात्। तत्र बीजाङ्कुरस्थले एकमेव वस्तु अनादिकालात् आगच्छति इति नैव दृष्टम्। तत्र प्रत्येकस्मिन् काले नूतनं बीजं नूतनः वृक्षः इत्येव खलु आगच्छति। एवञ्च तत्र एकस्य वस्तुनः अभावात्, एकस्य वस्तुनः अनादेः अभावात् सः पक्षः नैव स्वीकृतः, पूर्वमेव उक्तः। दृष्टान्तत्वेन सः न ग्राह्यः। एकवस्तुभावेन अपोदितत्वात्। तथा अनन्ततापि विज्ञानप्राप्तिकालप्रभवस्य मोक्षस्य आदिमतः न भविष्यति। यथा अनादेः अन्तवत्वं न सम्भवति, तथा आदिमतः विज्ञानप्राप्तिकालप्रभवस्य ब्रह्मज्ञानं यदा उत्पद्यते तस्मिन्नेव काले उत्पद्यते इति कृत्वा विज्ञानप्राप्तिकालप्रभवः मोक्षः। विज्ञानप्राप्तिकाले मोक्षो जायते चेत् आदिमत्वात् अन्तवत्वमपि स्यात्। घटादिषु अदर्शनात्, घटादिषु आदिमतां घटादीनां अनन्तता अदर्शनात्, अनन्ततायाः अदर्शनात् इत्यभिप्रायः। भवतु कश्चन आदिमान् घटादिः अन्तराहित्येन तिष्ठति इति लोके दृष्टं वा? नैव दृष्टं, कुत्रापि कस्मिन्नपि विषये न दृष्टम्। अतः मोक्षोऽपि यदि आदिमान् तर्हि तस्य नाशः अवश्यं भाति। भवतु अत्र अस्माकं सद्यः आगच्छति खलु, इदानीं विनाशः वर्तते, घटादीनां विनाशः। अयं नाशः ध्वंसः, घटध्वंसः सादिः, किन्तु अनन्तः, अन्तरहितः, नाशरहितः इत्युक्तौ तदेव अत्र अस्ति। पश्यतु, घटादिविनाशवत् तर्हि स्यात्
कुत्र अस्ति? घटादिविनाशवत् हम्म, अवस्तुत्वादिति अत्र वर्तते, तदेव तत् समाधाने वक्तव्यं भवति। आम्, घटादिनाशवत् स्यात् इति प्रश्ने सति अवगतं खलु, घटध्वंसः यथा सादिः अनन्तश्च तथा भवतु इति चेत् तर्हि अवस्तुत्वमपि वक्तव्यं भवति। अवस्तुत्वं नाम इदानीम् अभावरूपत्वं, मोक्षः अभावरूपः, अभावरूपश्चेत् पारमार्थिकत्वम् आत्मस्वरूपत्वं वक्तुं न शक्यते। सम्यक्, तदेव तथा च मोक्षस्य परमार्थ सद्भाव प्रतिज्ञा हानिः सिद्धांत हानि स्यात्। अवगतम्। असत्वादेव शशविषाणस्य इव आदिमत्वाभावश्च। एवञ्च असत्वं चेत् अभावरूपत्वं चेत् तस्य आदिमत्वमपि न स्यात्। अत्र अभिप्रायः कः इत्युक्तौ सिद्धान्तलेशसङ्ग्रहे एकः पक्षः आगतः। कः सः पक्षः इत्युक्तौ घटध्वंसो नाम अभावः घटव्यतिरिक्ततया, नाम घटध्वंसो नाम घटव्यतिरिक्ततया अभावः अनुवर्तमानः, कालान्तरेपि अनुवर्तमानः नाङ्गीकर्तव्यः। अवगतम्? कुतः? इदानीं घटोत्पत्तिः नाम कः? घटस्य उत्पत्तिर्नाम कः? अभाववत् कश्चन अतिरिक्तः पदार्थो वा नास्ति, घटस्य भावविकारः। घटस्य उत्पत्तिर्नाम घटस्य भावविकारः। घटस्य प्रथमक्षणमात्रवृत्तिभावविकारः सः उत्पत्तिः। एवं घटध्वंसः इत्यपि घटस्य अन्तिमकालमात्रवृत्तिभावविकारः, घटस्य अन्तकालमात्रवृत्ति भावविकारः ध्वंसः, उत्पत्तिवत् ध्वंसोऽपि घटस्य भावविकारमात्रं, स्थायी पदार्थः अभावान्तरं नास्ति इति एकः पक्षः वर्तते। सः पक्षः श्रेयान् इति अवश्यं भाति। तत्र आगच्छति चतुर्थे परिच्छेदे आगच्छति, तत्र पठामः। भवतु। एवञ्च सद्यः किमुक्तं भवति? यदि भावविकारत्वम् अङ्गीक्रियते ध्वंसस्य, तर्हि तस्य कथञ्चित् मुसलप्रहारेण घटध्वंसो जातः, न भावविकारो जातः भवतु, सः घटेन सह एव नष्टः। नष्टः इत्युक्तौ गतः इति वक्तुं शक्यते। अतिरिक्त अभावत्वं यदि स्वीक्रियते तर्हि अभावस्य अवस्तुनः उत्पत्तिरपि न स्यात्। एवञ्च प्रकृतेऽपि मोक्षस्यापि अभावरूपत्वम् अङ्गीकृत्यैव अनन्तता वक्तव्या। यद्येवम् अनन्तता उच्यते तर्हि परमार्थ मोक्षः परमार्थस्वरूपः इति प्रतिज्ञाहानिः एकः दोषः। किञ्च अभावत्वादेव अवस्तुत्वात् तस्य उत्पत्तिरपि न स्यात्, ज्ञानेन उत्पत्तिरपि न स्यात् इति दोषः तत्र उक्तः। अवगतः खलु? अग्रे गच्छामि। इदानीं मिथ्यात्वं वक्तुम् आरम्भः। एवञ्च अततो गत्वा अत्र किमस्ति? बन्धमोक्षयोः पारमार्थिकत्वं न वक्तव्यम्। इतरप्रपञ्च द्वैतप्रपञ्चात् बन्धमोक्षयोरपि मिथ्यात्वम् अवश्यं वक्तव्यम् इति। बन्धः यदि मिथ्या तर्हि बन्धविमोक्षणमपि मिथ्यैव इत्यभिप्रायः। भवतु इदानीं मिथ्या इत्यागतं खलु, अतः वैतथ्यप्रकरणे, पूर्वं वैतथ्यप्रकरणे द्वैतमिथ्यात्वसाधनाय ये हेतवः उक्ताः ते पुनः एकवारं स्मार्यन्ते। भवतु। आदावन्ते च यन्नास्ति वर्तमानेऽपि तत्तथा वितथैः सदृशाः सन्तः अवितथा इव लक्षिताः। भवतु। तत्र द्वितीयपरिच्छेदः जातो वा भवताम्? अनेनैव आरम्भो वा? वैतथ्यप्रकरणं खलु? किं भो?
द्वितीयपरिच्छेदस्य पाठो जातो वा? आं वैतथ्य चलति। आं तत्तु समाप्तमस्ति। समाप्तं, वैतथ्यप्रकरणं समाप्तं भवतु। हम्म, तत्र आगतम् अयमेव विषयः आगतः। आदावन्ते च यन्नास्ति वर्तमानेऽपि तत्तथा वितथैः सदृशाः सन्तः अवितथा इव लक्षिताः। नाम अतीव तत्र मया प्रयत्नः न क्रियते, केवलं स्मारयित्वा गच्छामि, अतः अतः पृष्टं केवलं। नावगतश्चेत् पृच्छतु। आदावन्ते च यन्नास्ति नाम घटादिकं स्वीकरोतु। सः घटः आदौ उत्पत्तेः प्राक् नास्ति, अन्ते पुनः ध्वंसानन्तरमपि नास्ति। आदावन्ते च यन्नास्ति घटादिकं तत् वर्तमानकालेऽपि तथैव नास्ति इत्येव। तद् आदावन्ते च यन्नास्ति वर्तमानेऽपि तत् तथैव नास्ति इत्येव अङ्गीकर्तव्यम्। तेन किम् आगच्छति? वैतथ्यम् आगच्छति। वितथैः सदृशाः वितथैः सदृशाः सन्तः अवितथा इव लक्षिताः। एवं वितथैः मिथ्याभूतैः सदृशाः सन्तः एते अवितथा इव लक्षिताः, अवितथाः सत्यप्रायाः इव दृश्यन्ते। अवगतं खलु? घटादिकम् एवं वितथैः मिथ्याभूत शुक्तिरजितादिपदार्थैः सदृशाः सन्तः, मिथ्याभूताः सन्तः लोके लौकिकैः अवितथाः इव लक्ष्यन्ते। भवतु। तत्र एवं यदि उच्यते वैतथ्यप्रकरणे कृतव्याख्यानौ श्लोकौ इह संसारमोक्षाभाव प्रसङ्गेन पठितौ। सम्यक्। इदानीम् अत्र शङ्का आगच्छति। घटादीनां मिथ्यासादृश्यं नाम मिथ्यात्वम् अङ्गीक्रियते। कथं मिथ्यात्वम् अङ्गीकर्तुं शक्यते? सप्रयोजनवत्वात्। नाम इदमस्ति खलु, अस्माभिः सत्यं मिथ्या इति कथं ज्ञातुं शक्यते? विसंवादिप्रवृत्त्या मिथ्यात्वं ज्ञायते खलु? विसंवादिप्रवृत्त्या ज्ञानस्य भ्रमत्वं निश्चीयते, तदा ब्रह्मविषयस्य मिथ्यात्वं पर्यवस्यति खलु? संवादिप्रवृत्त्या तु ज्ञानस्य प्रमात्वं तद्विषयस्य सत्यत्वम् अवगम्यते खलु? एवञ्च लोके घटादीनां सप्रयोजनत्वम् अस्ति, नाम संवादिप्रवृत्त्या सत्यत्वम् अवगम्यते। एवम् अवगम्यमाने कथं तत्र मिथ्यात्वं वक्तुं शक्यते? एवञ्च घटादिः सत्यः प्रयोजनवत्वात् आत्मवत् इति भवति। तथा अनुमाने कृते तत्र उच्यते सप्रयोजनता तेषां स्वप्ने विप्रतिपद्यते, तस्मात् आद्यन्तवत्वेन मिथ्यैव खलु ते स्मृताः। तेषां सप्रयोजनता इति यः हेतुरुक्तः, सप्रयोजनता इति हेतुः यः उक्तः, सः स्वप्ने विप्रतिपद्यते, स्वप्ने न सम्भवति, स्वप्ने व्यभिचरति इत्यभिप्रायः। नाम किमस्ति? घटादयः सत्याः प्रयोजनवत्वात्, सप्रयोजनत्वात् आत्मवत् इत्युक्तं खलु? इदानीं सत्यत्वाभाववति स्वाप्ने पदार्थे, नाम स्वाप्नः स्वाप्नं घटं स्वीकरोतु। स्वाप्ने घटे जलाहरणादि सप्रयोजनत्वं वर्तते, किन्तु सत्यत्वं नास्ति। एवञ्च सत्यत्वाभाववति सप्रयोजनत्वम् अस्ति इति कृत्वा तत्र व्यभिचारः। अवगतं खलु? एवं स्यात्। सप्रयोजनता तेषां स्वप्ने विप्रतिपद्यते, अतः किं कर्तव्यं? तस्मात् उक्तहेतुना आद्यन्तरहितत्वात् घटादयः मिथ्याभूताः आद्यन्तरहितत्वात् इत्येव उक्त। आद्यन्तरहितत्वात् शुक्तिरूप्यवत् स्वप्नादिवच्च इत्येव वक्तव्यम्। इति मिथ्यात्वमेव सिद्ध्यति। तस्मात् आद्यन्तवत्वेन मिथ्यैव खलु ते स्मृताः। आद्यन्तरहितत्वात् न, आद्यन्तवत्वात्। आदिर्वर्तते अन्तश्च वर्तते। आदौ अन्ते च यन्नास्ति इत्यस्य तस्य आदिर्वर्तते अन्तश्च वर्तते इति अर्थः परियोस्यति खलु? अतः आद्यन्तवत्वेन इत्येव हेतुः।
भवतु सर्वे धर्माः मृषा स्वप्ने कायस्यान्तर्निदर्शनात् संवृत्तेऽस्मिन् प्रदेशे वै भूतानां दर्शनं कुतः भवतु एतावत्पर्यन्तं किं जातं एतेषां वैतथ्यम् उक्तं स्वप्नदृष्टान्तेन खलु अथवा स्वप्ने व्यभिचारः प्रदर्शितः घटादीनां जाग्रत् पदार्थानां वैतथ्यं वक्तुं स्वप्नादिकं दृष्टान्तत्वेन स्वीकृतम् एवञ्च व्यभिचारश्च तत्र सप्रयोजनवत्वस्य व्यभिचारः प्रदर्शितः इदानीं तत्र पुनः एवं सन्दिह्यते पूर्वपक्षिभिः भवतु स्वप्नार्थानां मिथ्यात्वं कथं सिद्धम् यदि तत्र मिथ्यात्वं सिद्धं तदा एव व्यभिचारादिकं वक्तुं शक्यते दृष्टान्ततावत् कथं तस्य मिथ्यात्वम् इति चेत् उच्यते पश्यतु सर्वे धर्माः मृषा स्वप्ने कायस्यान्तर्निदर्शनात् इदानीं सूर्यचन्द्रादिकं पर्वतादिकं पुरपर्वतादिकं इदं सर्वमपि स्वप्ने दृश्यते कुत्र दृश्यते देहस्य अन्तः दृश्यते अवगतं शरीरस्य अन्तः अल्पे प्रदेशे अयं महान् प्रपञ्चः कथं दृश्यते तदेव पश्यतु संवृत्तेऽस्मिन् प्रदेशे वै संवृत्तं नाम अत्यल्पः प्रदेशः संवृत्तेऽस्मिन् संकुचिते प्रदेशे भूतानां दर्शनं कुतः पञ्चानां भूतानाम् अथवा प्राणिनां सर्वेषां कथं दर्शनं स्यात् तेन ज्ञायते स्वप्नः मिथ्या इति निमित्तस्य अनिमित्तत्वम् इष्यते भूतदर्शनात् इत्ययम् अर्थः प्रपञ्च्यते एतैः पूर्वम् उक्तं खलु भूतदर्शनात् परमार्थदर्शनात् निमित्तस्य अनिमित्तत्वं ज्ञानव्यतिरेकेण अर्थो नाम नास्ति इति यदुक्तं तस्यैव प्रपञ्चः नाम मिथ्यात्वम् उक्तं चेत् अन्ततः तदेव पर्यवस्यति खलु तत् भवतु अनन्तरश्लोकं पश्यामः न युक्तं दर्शनं गत्वा कालस्यानेमात् गतौ प्रतिबुद्धश्च वै सर्वः तस्मिन् देशे न विद्यते सुलभमस्ति तत्र वस्तुतः ब्रह्मसूत्रे इदं सर्वम् आगतं तत्र सन्धे सृष्टिराहः इति वर्तते खलु तत्र सन्धे सृष्टिराहः इति सूत्रे इदं सर्वं तत्र आनीतम् अयं सर्वोऽपि विचारः तत्र आगतः एते एव हेतवः उक्ताः पश्यतु न युक्तं दर्शनं गत्वा कालस्य अनियमात् गतौ भवतु देहस्य अन्तः सूर्यचन्द्रादीनां सर्वेषां दर्शनमिति नास्ति संवृत्ते संकुचिते देहप्रदेशे यदि सर्वेषां दर्शनं तर्हि मिथ्याभूतं स्यात् किन्तु देहात् बहिर्गत्वा तत्र विद्यमानं स्वयमेव गत्वा पश्यति तत्र श्रुतिवाक्यमपि भाष्ये उक्तं बहिष्कुलायादमृतश्चरित्वा इति कुलायं नाम शरीरं कुलायात् बहिः अमृतः सन्नेव चरित्वा अयं मृतो नास्ति अमृतश्चेदपि कुलायात् बहिर्गच्छति शरीरं त्यक्त्वा बहिर्गत्वा तत्र विद्यमानान् स्वाप्नान् पदार्थान् दृष्ट्वा पुनः आगच्छति इति श्रुतापि श्रूयते अतः भवतु स्वयमेव गत्वा गच्छति इदानीं कदाचित् काशीं दृष्टवान् इति स्वप्नः आगतः तर्हि स्वयं काशीं गत्वा पश्यति इत्येव भवतु कुतः संवृत्ते देशे काशीदर्शनम् इति चेत् तत्र उच्यते न युक्तं दर्शनं गत्वा कालस्य अनियमात् गतौ तत्र नियतः कालः नास्ति गन्तुम् इतः काशी गन्तव्यश्चेत् मैसूरतः काशी गन्तव्यं चेत् दिनद्वयं भविष्यति दिनद्वयं वा दिनत्रयं वा भविष्यति तावान् कालः नाम ट्रैन् मध्ये चेत् फ्लैट् मध्ये गन्तव्यं चेदपि एकघण्टा वा घण्टाद्वयं वा भवति खलु इतः एर्पोर्ट् गत्वा तत्र किञ्च मैसूरतः साक्षात् न भवति बेङ्गलूर् गत्वा ततः फ्लैट् स्वीकृत्य गन्तव्यं भवतु एवं महान् प्रयासः दृश्यते स्वप्ने तावत् प्रयासम् अकृत्वा झटिति तत्र प्रत्यक्षो भवति जीवः काश्याम् अपेक्षितः समयोपि तत्र नास्ति एकनिमेषाभ्यन्तरे इदानीमेव सुप्तः सः
क्षणाभ्यन्तरे काश्यां गच्छति। अपेक्षितः कालः तत्र नास्ति खलु गन्तुम्। एवञ्च कालस्य अनियमात् गतौ नियतस्य कालस्य अभावात् गमनार्थं अयं बहिष्कुलायात् गत्वा न पश्यति, शरीरस्य अन्तः एव पश्यति। किञ्च प्रतिबुद्धश्च वै सर्वः तस्मिन् देशे न विद्यते। यदा अयं प्रतिबुद्धो भवति स्वप्नात्, नाम तत्रैव काशीं पश्यन्नेव झटिति प्रतिबुद्धः, सः कुत्र भविष्यति? काश्यां भविष्यति वा मैसूर् मध्ये भविष्यति वा? मैसूर् मध्ये एव भविष्यति। प्रतिबुद्धश्च वै सर्वः तस्मिन् देशे स्वप्ने दृश्यमाने देशे न विद्यते। अतः अपि ज्ञायते तत्र न गच्छति इति। श्रुतावपि तत्र केवलं अन्यार्थत्वेन, नाम अन्यत् किञ्चित् वक्तव्यम् इति दृष्ट्या तत्र केवलं गौणः वाक्यप्रयोगः कृतः। बहिष्कुलायादिव चरित्वा इवकारः तत्र योजनीयः। बहिर्गत्वा यथा पश्यति तथा पश्यति इति। नाम अयं कुलायात् बहिर्गतो वा इतिवत् भवति, तथा सर्वं सत्यमेव पश्यति। यथा जागरणे सर्वं सत्यमेव पश्यति, तथा स्वप्नेपि सर्वं सत्यमेव पश्यति। बहिष्कुलायात् अमृतस्सन्नेव कुलायात् बहिरागतः इति वत् इति योजनीयं तत्र श्रुतौ। भवतु। अनन्तरं श्लोकं पश्यामः। मित्राद्यैः सह सम्बन्धः सम्बुद्धो न प्रपद्यते, गृहीतं चापि यत्किञ्चित् प्रतिबुद्धो न प्रपद्यते। भवतु। मित्राद्यैः सह सम्मन्त्र्य तदेव मन्त्रणं प्रतिबुद्धः न प्रपद्यते। इदानीं सर्वे मिलामः इति मित्राः, इदानीं 10th क्लास् मित्राः सर्वेपि रीयूनियन् कुर्वन्ति खलु, एवं कुर्मः इति चिन्तयित्वा तत्र स्वप्ने मिलिताः सर्वे। इदानीं झटिति तस्य उत्थितरागता सम्बुद्धः सः पश्यति, कोऽपि एकोऽपि मित्रो न भवति, अयम् एकाकी भविष्यति। एवञ्च मन्त्रणादिकं तत्र नैव पश्यति प्रतिबुद्धः। मित्राद्यैः सह सम्मन्त्र्य सम्बुद्धः एकमपि न पश्यति, गृहीतञ्चापि यत्किञ्चित् प्रतिबुद्धो न पश्यति। गृहीतञ्च यत्किञ्चित् हिरण्यादि न प्राप्नोति। इदानीं कस्यचित् एवं स्वप्नः आगतः इति चिन्तितम्। किमिति, मया एकत्र कार्यक्रमार्थं कुत्रचित् गतं। तत्र दक्षिणात्वेन हिरण्यं दत्तवन्तः, सुवर्णम् इति मम स्वप्नः आगतः। भो, तत्र सुवर्णं दत्तं वा इति चिन्तयन् अहं सम्बुद्धो भवामि। गृहीतं तावता, किन्तु हस्ते सुवर्णमस्ति वा? नास्ति। अतः स्वप्नार्थः मिथ्या। गृहीतञ्चापि यत्किञ्चित् सम्बुद्धः न पश्यति। अनन्तरं श्लोकं। स्वप्ने च वस्तुकः कायः पृथगन्यस्य दर्शनात्, यथा कायस्तथा सर्वं चित्तदृश्यम् अवस्तुकम्। स्वप्ने च स्वप्ने च अटन् दृश्यते यः कायः सः अवस्तुकः, ततोऽन्यस्य स्वप्नदेशस्य पृथक् कायान्तरस्य दर्शनात्। भवतु। अत्र किमस्ति? स्वाप्नशरीरस्य मिथ्यात्वम् इदानीम् उच्यते। स्वप्ने अटन् यः उपलभ्यते देहः, सः देहः क्षणात् अन्यद् भविष्यति। इदानीम् अहं मनुष्यः इत्येव चिन्तयन् भवामि। झटिति तत्र अहं सिंहः इति वद आगच्छति स्वप्नः। एवञ्च अटन् यः उपलभ्यते शरीरं, तद्वैलक्षण्येन पुनः शरीरान्तरमपि दृश्यते। तत्र पश्यतु। अतः अयम् अवस्तुकः, मिथ्याभूतः अयं देहः। स्वप्ने च अटन् दृश्यते यः कायः सः अवस्तुकः, ततः अन्यस्य
स्वप्नदेशस्थस्य पृथक् कायान्तरस्य दर्शनात् देहान्तरस्य दर्शनात् यथा स्वप्नदृश्यः कायः असन् तथा सर्वं चित्तदृश्यम् अवस्तुकं जागरितेऽपि चित्तदृश्यत्वात् इत्यर्थः। एवञ्च अत्र अन्ततो गत्वा किम् आनीतं चित्तदृश्यः अयं कायः यथा असन् अविद्यमानः मिथ्याभूतः तद्वत् अन्यदपि किमपि नास्ति अत्र चित्तदृश्यत्वादेव जागरितेऽपि यथा स्वप्नं नास्ति तथा चित्तदृश्यत्वात् जागरितेऽपि किमपि नास्ति सर्वं मिथ्याभूतमेव एवञ्च विमतं मिथ्या चित्तदृश्यत्वात् स्वाप्नदेहादिवत् इति तत्र अनुमानम् उक्तं भवति। स्वप्नसमत्वात् असज्ज असज्जागरितमपि इति प्रकरणार्थः अवगतम्। स्वप्नसमत्वात् असज्जागरितं जागरितमपि असत् इति अस्य प्रकरणस्य अर्थः। एकं निमेषम् इदानीम् आगच्छामि। अवगत अयं विषयः अवगतः खलु? अग्रे गच्छामः। ग्रहण ग्रहणात् जागरित ग्रहणात् जागरितवत् तद्धेतु स्वप्न इष्यते तद्धेतुत्वात् तस्यैव सज्जागरितमिष्यते। अस्य अर्थः कः इति पश्यामः। इतश्च असत्वं जाग्रद्वस्तुनः असत्वं हेत्वन्तरेणापि उच्यते। कथम् इत्युक्तौ जागरितवत् जागरितवत् ग्रहणात् इति वर्तते खलु। जागरितवत् इत्यत्र तदस्य अस्ति अस्मिन् इति मतुः इति नार्थः। तत्र मतुः प्रत्ययः न ग्राह्यः किन्तु सादृश्यवतिः तद्वदन्ति जागरितवत् जागरितस्य इव इति व्याख्यानं कुर्वन्ति। ग्रहणात् जागरितस्य इव ग्रहणात् ग्राह्यग्राहकरूपेण स्वप्नस्य तज्जागरितं हेतुः अस्य स्वप्नस्य सः स्वप्नः तद्धेतुः इति वर्तते खलु। ग्रहणात् जागरितवत् तद्धेतु स्वप्न इष्यते। तद्धेतुः नाम सः जागरितं हेतुः यस्य सः तद्धेतुः कः? स्वप्नः। जागरितकार्यं जागरणकार्यम् इत्यर्थो लभ्यते। तदेव वदन्ति। पश्यतु सः स्वप्नः तद्धेतुः जागरितकार्यम् इष्यते। स्वप्नः जागरितकार्यं कुतः इष्यते? जागरितवत् ग्रहणात्। जागरे यथा सर्वं दृश्यते तद्वदेव स्वप्नेऽपि दृश्यते इति कृत्वा जागरितवत् ग्रहणात् स्वप्नः जागरितकार्यं जागरणस्य कार्यं नाम ज्ञायते खलु। अत्र इदानीं जागरणकाले दृश्यमानं सर्वमपि संस्काररूपेण तिष्ठति। तत् संस्कारस्य उद्बोधद्वारा स्वाप्नप्रपञ्चस्य उत्पत्तिर्भवति इति जागरणकार्यं तस्य वर्तते। जागरितकार्यं कार्यत्वम्। एवं तद्धेतुत्वात् जागरितकार्यत्वात् स्वप्नस्य किं भवेत्? तद्धेतुत्वात् जागरितकार्यत्वात् तस्य स्वप्नदृशः एव स्वप्नदृशः एव सत् जागरितं न त्वन्येषाम् यथा स्वप्नः इत्यभिप्रायः। नाम इदानीं पश्यतु। इदानीं स्वप्नः वर्तते। स्वप्नः स्वप्नद्रष्टुः एव दृश्यते वा अन्येनापि दृश्यते वा? नाम मम स्वप्नश्चेत् ममैव दृश्यते सः स्वप्नः, अन्यस्य न दृश्यते खलु। एवमेव स्वप्नसाम्यात् नाम जागरितजन्यत्वात् स्वप्नस्य जनके जागरणेऽपि तस्यैव द्रष्टुः अयं प्रपञ्चः दृश्यते। पुरुषान्तरस्य अयं प्रपञ्चः न दृश्यते। सिद्धान्तसङ्ग्रहे एकः पक्षः आगतः। सर्वं मिथ्या इत्युच्यते खलु। मिथ्यात्वे तर्हि
इदं वक्तव्यं नाम साक्षिमात्रवेद्यत् अनन्यवेद्यत्वं वक्तव्यम्। एकेन वेद्यते चेत् अन्येन न वेद्यते इत्युक्तौ सत्यं मया दृश्यमानः प्रपञ्चः अन्यः, अन्येन दृश्यमानः प्रपञ्चः अन्यः, एवञ्च प्रत्येकं भिन्नः भिन्नः एव प्रपञ्चः दृश्यते। स्वस्वाज्ञानकल्पितः प्रपञ्चः स्वेन स्वेन दृश्यते। मदज्ञानकल्पितं प्रपञ्चम् अहं पश्यामि, तवाज्ञानकल्पितं प्रपञ्चं भवान् पश्यसि इति रीति एव वक्तव्यम्। तर्हि मया यः घटः दृष्टः स एव त्वयापि इत्युच्यते खलु। अस्य प्रतिभिज्ञानस्य का गतिः इत्युक्तौ कदाचित् अस्य रज्जुसर्पभ्रमस्थले मया यः रज्जुसर्पः दृष्टः अथवा मया यः सर्पः दृष्टः स एव त्वयापि दृष्टः इति कदाचित् भ्रान्तिकालेपि स्यात् खलु। इदानीं कदाचन द्वौ गच्छतः कुत्रचित्, तत्र उभयोरपि रज्जुं दृष्ट्वा सर्पभ्रमः जातः। इदानीं एकैकाज्ञानकार्यत्वात् तत्र पृथक् पृथक् एव सर्पोत्पत्तिः सर्पभ्रमः वक्तव्यः। नाम देवदत्तस्य जातः सर्पभ्रमः अन्यः, यज्ञदत्तस्य जातः सर्पभ्रमः अन्यः। एकत्रैव जातः, एकत्रैव एकदा एककाले एव जातः भ्रमः, तथापि स्वस्वाज्ञानपरिकल्पितत्वात् भ्रमभेदः तत्र वक्तव्यः। एवञ्च यज्ञदत्तेन दृश्यमानः रज्जुसर्पः अन्यः, देवदत्तेन दृश्यमानः रज्जुसर्पः अन्यः, तथापि य एव त्वया दृष्टः स एव मयापि इति यथा प्रत्यभिज्ञानं तद्वत् प्रकृतेऽपि भविष्यति। एवञ्च तत्र प्रत्यभिज्ञानं भ्रान्तिरूपमेव प्रत्यभिज्ञानं। कुत्र य एव सर्पः त्वया दृष्टः स एव मयापि इत्यत्र प्रत्यभिज्ञानं भ्रमः। एवं प्रकृतेऽपि प्रत्यभिज्ञानं भ्रमः। प्रकृते नाम य एव घटः जागरितः घटः त्वया दृष्टः स एव मयापि इत्यस्यापि ज्ञानस्य भ्रमत्वम् अङ्गीकर्तव्यम्। तावत् खलु। यथा स्वप्नः स्वप्नदृशः एव स्वप्नदृश तदेव पश्य, यथा स्वप्नः स्वप्नदृश एव सन् साधारण विद्यमान वस्तुवत् अवभासते, तथा तत्कारणत्वात् नाम स्वप्नकारणत्वात् साधारण विद्यमान वस्तुवत् अवभासमानं न तु साधारणं विद्यमान वस्तु स्वप्नवदेव इत्यभिप्रायः। सर्वसाधारणम् इति भाति किन्तु न सर्वसाधारणं, केवलं स्वसाक्षिवेद्यम् अनन्यवेद्यम् इत्युच्यते खलु। तथा अनन्यवेद्यः अयं प्रपञ्चः अनन्यवेद्य स्वप्नकारणत्वात्। अवगतम्। तथा प्रपञ्चः अनन्यवेद्यः किं स्वप्नकारणत्वात्, अनन्यवेद्य स्वप्नकारणत्वात् इति वक्तव्यम्। परिष्कारः कर्तव्यः अनुमानप्रयोगस्य। भवतु, चिन्ता नास्ति, अनन्तरं पश्यामः। भवतु, श्लोकस्य तात्पर्यम् अवगतं खलु। स्वप्नदृश्यस्य नाम स्वप्नकारणत्वात् जागृतस्य अनन्यवेद्यत्वम् उच्यते। अग्रे गच्छामः। उत्पादस्य अप्रसिद्धत्वात् अजं सर्वम् उदाहृतं न च भूतादभूतस्य सम्भवोऽस्ति कथञ्चन। पश्यतु, ननु स्वप्नकारणत्वे जागरितवस्तुनः ननु जागरितवस्तुनः स्वप्नकारणत्वेपि न स्वप्नवदवस्तुत्वम्। जागरितं स्वप्नकारणं भवतु, तेन तावन्मात्रेण तस्य अवस्तुत्वं, जागरितस्य अवस्तुत्वं मिथ्यात्वं नागच्छति। अत्यन्तचलो हि स्वप्नः जागरितं तु स्थिरं लक्ष्यते। सत्यमेवम् अविवेकिनां स्यात्। सत्यम् एवम् अविवेकिनां स्यात्। अवगतम्। अत्यन्तचलो हि स्वप्नः दृश्यते, जागरितं तु स्थिरं लक्ष्यते इति अनयोः
चलत्वस्थिरत्ववैलक्षण्यं वर्तते वैलक्षण्येन कारणत्वेपि मिथ्यात्वं मास्तु इति चेत् सत्यम् अविवेकिनाम् एवं वैलक्षण्यम् उपलभ्यते विवेकिनां तु न कस्यचित् वस्तुनः उत्पादः प्रसिद्धः उत्पादः प्रसिद्धः अतः अप्रसिद्धत्वात् उत्पादस्य उत्पादस्य आत्मैव सर्वं सर्वमित्यजं सर्वम् उदाहृतं वेदान्तेषु सबाह्याभ्यन्तरो हिजः इति तत्र किमस्ति श्लोकः न च तद् नास्ति उत्पादस्य अप्रसिद्धत्वात् अजं सर्वम् उदाहृतं तेन किमुक्तं वैलक्षण्यं दृश्यते इत्युक्तौ वैलक्षण्यं किमपि नास्ति कुतो नास्ति इत्युक्तौ अजत्वादेव सर्वं समानम् अजायमानत्वादेव सर्वं समानं तदेव उत्पादस्य अप्रसिद्धत्वात् उक्तयुक्तिभिः एतावत्पर्यन्तम् उक्तयुक्तिभिः सर्वस्यापि प्रपञ्चस्य उत्पादः अप्रसिद्धः उत्पत्तिः नैव प्रसिद्धः तस्मात् कारणात् सर्वम् अजं जातम् एवञ्च सर्वमजम् इत्यस्य कः अभिप्रायः स्यात् घटः अजः इति न सर्वमपि अजस्वरूपेण अजं सर्वमपि अजस्वरूपं ब्रह्मस्वरूपं तदेव वेदान्तेषु अपि कथ्यते आत्मैव सर्वमजं सर्वम् उदाहृतं वेदान्तेषु सबाह्याभ्यन्तरो ह्यजः इत्यनेन यदपि मन्यसे जागरितात् सतः असत् स्वप्नः जायते इति तदसत् न भूताद् विद्यमानात् अभूतस्य असतः सम्भवोऽस्ति लोके न ह्यसतः शशविषाणादेः सम्भवः दृष्टः कथञ्चिदपि किञ्च पूर्वपक्षिणः कः अभिप्रायः स्यात् स्वप्नकारणत्वेपि तस्य सत्यत्वमेव जागरितस्य इत्यत्र नाम सत्यस्वरूपात् कारणात् जागरितात् असत्यस्य स्वप्नस्य उत्पत्तिः इत्येव खलु सत्यात् असत्योत्पत्तिः कुत्रापि दृष्टो वा लोके असत्यात् सत्योत्पत्तिः नैव दृष्टा यथा घटात् सत्यात् घटात् अथवा मृत्तिकाद्वा मृत्तिकायाः मृत्तिका एवञ्च सत्यस्वरूपायाः मृत्तिकायाः अथवा सत्यात् मृत्पिण्डात् असत्यस्य असतः शशविषाणादेः उत्पत्तिर्दृष्टो वा उत्पत्तिर्दृष्टा वा नास्ति खलु एवञ्च सत्यात् असत्यस्य उत्पत्तिः कुत्रापि न दृष्टा इति कृत्वा अत्रापि सत्यात् जागरितात् स्वप्नस्य उत्पत्तिः न स्यात् एवञ्च स्वप्नकारणत्वात् नाम असतः स्वप्नस्य कारणं भवति जागरितम् अतः स्वप्नवत् असदेव भवितुम् अर्हति अवगतम् सतः असदुत्पत्तिर्न भवति इति कृत्वा तत् कारणत्वम् अङ्गीकर्तुं स्वप्नकारणत्वम् अङ्गीकर्तुं जागृतस्यापि असत्वं मिथ्यात्वम् अङ्गीकर्तव्यम् इत्यभिप्रायः उत्पादस्य अप्रसिद्धत्वात् उत्पादस्य अप्रसिद्धत्वात् अजं सर्वम् उदाहृतं न च भूताद् अभूतस्य सम्भवोऽस्ति कदाचन न च भूतात् अभूतस्य सम्भवोऽस्ति कथञ्चन भूतात् सत्यात् अभूतस्य असत्यस्य उत्पत्तिः कुत्रापि नास्ति भवतु अग्रे गच्छामः असज्जागरिते दृष्ट्वा स्वप्ने पश्यति तन्मयः असत्स्वप्नेऽपि दृष्ट्वा च प्रतिबुद्धो न पश्यति भवतु अत्र किमस्ति ननु उक्तं त्वयैव स्वप्नः जागरितकार्यम् इति तत् कथम् उत्पादः अप्रसिद्धः इत्युच्यते शृणु तत्र यथा कार्यकारणभावः अस्माभिरभिप्रेयते इति अभिप्रेतः इति भवतु अत्र प्रश्नः आगतः गतश्लोके किमागतम् उत्पादस्य अप्रसिद्धत्वम् अजं सर्वम् उदाहृतम् इत्युक्तम् उत्पादस्य अप्रसिद्धत्वम् उत्पत्तिर्नास्ति अप्रसिद्धः इत्युक्तं किन्तु जागरितात् स्वप्नः जायते
इत्यपि च त्वया उच्यते। उत्पत्तिरेव नास्ति इति वदता त्वया स्वप्नस्य जागरितादुत्पत्तिः कथं कथं वक्तुं शक्यते इति चेत् तत्र कार्यकारणभावः अस्माभिः कीदृशः अङ्गीक्रियते इति प्रथमतः पश्यतु। जानातु, जानीहि इति वदन्ति। शृणु तत्र यथा कार्यकारणभावः अस्माभिः अभिप्रेतः इति। असत् अविद्यमानं रज्जुसर्पवत् विकल्पितं वस्तु जागृते दृष्ट्वा तद्भावभासितः तन्मयः स्वप्नेपि जागृतवत् ग्राह्यग्राहकरूपेण विकल्पयन् पश्यति तथा तथा असत् स्वप्नेपि दृष्ट्वा च प्रतिबुद्धः न पश्यति। चशब्दात् तथा जागृतेऽपि दृष्ट्वा स्वप्नेऽपि न पश्यति इति कदाचित्। तस्मात् जागरितं स्वप्नहेतुरित्युच्यते न तु परमार्थसत् इति भवति। तत्र पश्यतु, जागरिते असत् दृष्ट्वा, असत् नाम रज्जुसर्पादिकं मिथ्याभूतं जागरिते दृष्ट्वा किं करोति, स्वप्नेऽपि तन्मयः सन् पश्यति, तद्भावभावितः सन् स्वप्नेऽपि रज्जुसर्पं पश्यति कदाचित्। एवमेव असत् स्वप्नेऽपि दृष्ट्वा च प्रतिबुद्धो न पश्यति। स्वप्ने असत् दृष्ट्वा, स्वप्ने सर्वम् असन्मयं सर्वं दृष्ट्वा प्रतिबुद्धः सन् किमपि न पश्यति। कदाचित् जागृते दृष्टं स्वप्ने न पश्यति, स्वप्ने दृष्टं जागृते न पश्यति, जागृते दृष्टं स्वप्ने पश्यति, स्वप्नदृष्टं जागृते अपि पश्यति इति तथा दृष्टिर्वर्तते इति कृत्वा नाम एवं वक्तव्यं। वस्तुतः जागरितकार्यत्वं वक्तव्यं खलु, अतः एतावत्पर्यन्तमेव अस्माभिः ग्राह्यं। जागरिते दृष्टं सर्वमपि नाम जागरिते दृष्टं सः द्रष्टा स्वप्ने पश्यति, किन्तु जागरिते दृष्टं तु स्वप्ने न पश्यति। अतः एवं रीत्या अस्ति इति कृत्वा स्वप्नः जागरितकार्यम् इति कार्यकारणभावः अस्माभिः अङ्गीकृतः। न तावता उत्पत्तेः पारमार्थिकत्वं भवति, वस्तुतत्वं भवति। अवगतम्? नाम उत्पादस्य अप्रसिद्धत्वात् इत्यत्र किम् उक्तम् इत्युक्तौ परमार्थतः उत्पत्तिर्नास्ति इत्येव उक्तम्। एवञ्च अविद्यमानस्य मिथ्याभूतस्य उत्पत्तिश्चेत् सा उत्पत्तिरपि मिथ्याभूत एव भवति। अतः तादृश उत्पत्ति अङ्गीकारे अस्माकं क्लेशो नास्ति। परमार्थरूपा उत्पत्तिरङ्गीक्रियते चेदेव अस्माकं क्लेशः इत्यभिप्रायः। स्थापयामः अत्र।